ओम श्री सीतारामचंद्राभ्यां नमः। अथ अष्टमः सर्गः। शतस्य मध्ये भवनस्य संस्थितो महद्विमानं मुनिरत्नचित्रितं प्रतप्तजाम्बूनदजालकृत्रिमं ददर्श धीमान् पवनात्मजः कपिः तदप्रमेयप्रतिकारकृत्रिमं कृतं स्वयं साध्विति विश्वकर्मणा। दिवं गते वायुपथे प्रतिष्ठितं व्यराजतादित्यपथस्य लक्ष्मतत् न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्घरत्नवत् न ते विशेषा नियतः सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत्। तपः समाधान पराक्रमार्जितं मनः समाधान विचारचारिणम् अनेक संस्थान विशेष निर्मितं ततस्ततस्तुल्य विशेष निर्मितं मनः समाधाय तु शीघ्रगामिनं दुराशदं मारुततुल्यगामिनं महात्मनां पुण्यकृतां महर्षीणां यशस्विनाम् अग्र्यमुदामिवालयम् विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितम् मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यत्कुण्डलशोभितानना महासना व्योमचरा निशाचरा बिभृत्तविध्वस्तविशाललोचना महाजवाभूतगणा सहस्रशः वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि चारुदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमा। इत्यार्थ श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे अष्टमः सर्गः। ओम श्री सीतारामचंद्रार्पणमस्तु। अथ नवमः सर्गः। तस्यालय वरिष्ठस्य मध्ये विमलमायतं ददर्श भवनश्रेष्ठं हनुमान मारुतात्मजा अर्धयोजन विस्तीर्णमायतं योजनं महत् भवनं राक्षसेन्द्रस्य बहुप्रासादसंकुलं मार्गमानस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्राम हनुमान नरिशूदनः उत्तमं राक्षसावासं हनुमान अवलोकयन् आससादाथ लक्ष्मीवान् राक्षसेन्द्र निवेशनं चतुर्भिषाणैर्दुर्दैस्त्रिभिषाणैस्तथैव च परिक्षिप्तमसंबाधं रक्षमाणमुदायुधे राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतं तन्नक्रमकराकिरणं तिमिङ्गिल झषाकुलं वायुवेग समाधूतं पन्नगैरिव सागरं या हि वैश्रवणे लक्ष्मीर्या चन्द्रे हरिवाहने सा रावणगृहे रम्या नित्यमेवानपायिनी या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वारिद्धि रक्षो गृहेस्पृह तस्य हर्म्यस्य मध्यस्थ व्यस्मचान्यत् सुनिर्मितं बहुनिर्योः संयुक्तं ददर्श पवनात्मजा ब्रह्मनुवर्थे कृतं दिव्यं दिवि यद् विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितं परेण तपसा लेभे यत् कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तद् राक्षसेश्वरः। इह मृगसमायुक्ते कार्तस्वर हिरण्मये सुकृतैराचितं स्तम्भे प्रदीप्तमिव च श्रिया मेरुमन्दरसङ्काशैरुल्लिखद्भिरिवाम्बरं कूटागारे शुभागारे सर्वतः समलङ्कृतं ज्वलनार्कप्रतीकाशै सुकृतं विश्वकर्मणा हेमसोपानयुक्तं च चारुप्रवरवेदिकं जाल वातायनयुक्तं काञ्चन स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकं विद्रुमेण विचित्रेण मणिभिश्च महाधने निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितं चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धेना युक्तमादित्यतरुणोपमं कूटागारैर्वराकारैर्विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यमारूढोह महाकपि तत्तस्थः सर्वतो गन्धं पानभक्षान्न सम्भवं दिव्यं सम्मूर्छितं शीघ्रं रूपवन्तमिवानिलं सगन्धस्थं महासत्वं बन्धुर्बन्धुमिवोत्तमम् इत एहित्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितः शालां ददर्श महतीं शिवां रावणस्य महाकान्तं कान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविराजितां स्फाटिकैरावृततलां दन्तान्तरितरूपिकां मुक्ताभद्रप्रवालैश्च रूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबहुस्तम्भभूषितां समैर्ऋजुभिरत्युच्चैः समन्तात् सुविभूषितैः अस्तम्भैः पक्षैरिवात्युच्चैर्दिवं संप्रस्थितामिव महत्या कुथयास्तीर्णा पृथ्वीलक्षणाङ्कया पृथ्वीमिव विस्तीर्णा सराष्ट्रगृहशालिनीं नादितां मत्तविगैर्दिव्यगन्धादिवासितां परार्ध्यास्तरणोपेतां रक्षोदीपनिषेवितां धूम्रां गुरुधूपेन विमलां हंसपाण्डुरां पत्रपुष्पोपहारेण कल्मासीमिव सुप्रभां मनसो मोदजननीं वर्णस्यापि प्रसाधनीं तां शोकनाशिनीं दिव्यां श्रियः सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयमिन्द्रस्यापि पुरी भवेत् सिद्धिर्वेयं परा हि स्यादित्यं
तस्यमन्यत् मारुति प्रध्यायत इवा पश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तेर्देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्त्यभ्यमन्यत ततो पश्यत् कुथासीनं नानावर्णाम्बरस्रजं सहस्रं वर्णारीणां नानावेशविभूषितं परिवृत्तेर्धरात्रे तु पाननिद्रावसङ्गतं क्रीडित्वोपरतं रात्रौ प्रसुप्तं बलवत्तदा तत्तः प्रसुप्तं विरुरुचे निःशब्दान्तर्भूषितं निःशब्दहंसभ्रमणं यथा पद्मवनं महत् तासां समृतदान्तानि मीलिताक्षीणि मारुति अपश्यत् पद्मगन्धीनि वदनानि सुयोषितां प्रबुद्धानिव पद्मानि तासां भूत्वा क्षपाक्षये पुनः समृतपत्राणि रात्राविव बभूस्तदा इमानि मुखपद्मानि नियतं मत्खट्पदा अम्बुजानि फुल्लानि प्रार्थयन्ति पुनः पुनः इति वामन्यत् श्रीमानुपपत्या महाकपि मेनेहि गुणतस्थानि शमानि सलिलोद्भवै सा तस्य सुशुभे शाला ताभिस्त्रेभिर्विराजिता शरदीव प्रसन्नाद्योस्ताराभिरभिशोभिता स च ताभिः परिवृतः सुशुभे राक्षसाधिप यथा हिडुपति श्रीमस्ताराभिरिव संवृतः जास्यवन्त्यम्बरात् ताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृष्णा इति मेने हरिस्तदा तारानामिव सुव्यक्तं महतीनां शुभार्चिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषितां व्यावृत्तकच्छपीनस्रक् प्रकीर्णवरभूषणाः पानव्यायां कालेषु निद्रोपहत चेत् स व्यावृत्ततिलकाः काश्चिदुद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित् परं योषितः मुक्ताहारवृताश्चान्याः काश्चित् प्रस्रस्तवाससः व्याविद्धरसनादामा किशोर्ज इव वाहिताः अकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिताः फुल्ला लता इव महावने चन्द्रांशुकिरणाभाश्च हाराः कासाञ्चिदुद्गताः हंसा इव बहुषुप्तास्तन्मध्येषु योषिताम् अपरासां च वैदुर्याः कादम्बा इव पक्षिणा हेमसूत्राणि चान्यासां चक्रवाका इवाभवन् हंसकारण्डवोपेताः चक्रवाकोपशोभिता आपगा इव तारेजुर्जघनैः पुलिनैरिव किङ्किणीजालसङ्काशास्ता हेम विपुलाम्बुजा भावग्राहा यशस्तीराः सुप्ता नद्य इवा बभूः मृदुस्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिता बभूवुर्भूषणानिव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चित् मुखमारुतकम्पिता उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे बवल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषां मुखमारुतसङ्कम्पैर्मन्दं मन्दं च योषितां शर्करासवगन्धः स प्रकृत्या सुरभिः सुखः तासां वदन् निःश्वास शिशेवे रावणं तदा रावणानन् शङ्काश्च काश्चिद् रावणयोषिता मुखानि च सपत्नीनाम् उपाजिघ्रन् पुनः पुनः अत्यर्थं सक्तमनसो रावणेता वरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा बाहूनुपनिधायान्याः परिहार्दविभूषितान् अंशुकानि च रम्यानि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्यास्तस्याः काचित् पुनर्भुजम् अपरा त्वङ्कमन्यस्यास्तस्याश्चाप्यपरा कुचौ ऊरुपार्श्वकटिपृष्ठा मन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवसानुगा अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमानाः सुमध्यमाः एकीकृतभुजाः सर्वाः शुशुकुस्तत्र योषिता अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हिंसा मालेव ग्रथिता सूत्रे सुषुभे मत्तखट्पदा लतानां माधवे मासी फुल्लानां वायुसेवनात् अन्योन्यमाला ग्रथितं संसक्तकुसुमोच्चयं प्रतिवेष्टितसुस्कन्धा मन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेकः शक्या धातुं भूषणाङ्गाम्बरस्रजां रावणे सुखसंविष्टे ताः स्त्रियो विविधप्रभा ज्वलन्तः काञ्चना दीपाः प्रेक्षन्तो निमिषा इव राजर्षिर्विप्रदैत्यानां गन्धर्वाणां च योषिता रक्षसां चाभवन् कन्यास्तस्य कामवशङ्गताः युद्धकामेन ताः सर्वा रावणेन हृताः स्त्रियः समदा मदनेनैव मोहिताः काश्चिदागता न तत्र काश्चित् प्रमदाः प्रसह्य विरजोपपन्नेन गुणेन लब्धा न चान्यकामापि न चान्यपूर्वा विना वरार्हं जनकात्मजां तु न चाकुलीना न च हीनरूपा न दक्षिणा नानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा महाराक्षसराजभार्या सुजातमस्येति हि सा
साधु बुद्धे पुनः शोचिन्तयदात्तरूपो ध्रुवं विशिष्टा गुणतो हि सीता अथायमस्यां कृतवान् महात्मा लंकेश्वरः कष्टमनार्ज कर्म। इत्यार्थ श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुंदरकांडे नवमः सर्गः श्री सीतारामचन्द्रार्पणमस्तु। अथ दशमः सर्गः तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनं दन्तकाञ्चनचित्राङ्गैर्वैदुर्यश्च वरासने महार्हास्तरणोपेतैरुपन्नं महाधने तस्य चैकतमे देशे दिव्यमालोपशोभितं ददर्श पाण्डुरं छत्रं ताराधिपतिसन्निभं जातरूपपरिक्षिप्तं चित्रभानोः समप्रभम् अशोकमालाविततं ददर्श परमासनं बालव्यजनहस्ताभिर्विद्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितं परमास्तरणास्तीर्णमाविकाजिन संवृतं दामभिर्वरमाल्यानां समन्तादुपशोभितं तस्मिन् जीमुत्सङ्कासं प्रदीप्तोज्ज्वलकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदं सतडिद्गुणं वृत्तमाभरणैर्दिव्ये स्वरूपं कामरूपिणं सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरं क्रीडित्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहं पीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे सैने वीरं प्रसुप्तं राक्षसाधिपम् निःश्वसन्तं यथा नागं रावणं वानरोत्तमः आसाद्य परमोद्विग्ना सोपा सर्पत् सुभीतवत् अथारोहणमासाद्य वेदिकान्तरमाश्रिता क्षिवं राक्षसार्धूलं प्रेक्षते स्म महाकपिः सुशुभे राक्षसेन्द्रस्य स्वप्तः शयनं शुभं गन्धस्तिनि संविष्टे यथा प्रस्रवणं महत् काञ्चनाङ्गद सन्नद्धौ ददर्श स महात्मना विक्षिप्तो राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमो ऐरावत् विषाणाग्रेणापीडन् कृतव्रणो वज्रोल्लिखित पीनांसो विष्णुचक्रपरीक्षितो पीनो समसुजातांसो संगतो बलसंयुतो सुलक्षन्नखांगुष्ठो स्वंगुलीयकलक्षितो संहतो परिघाकारो वृत्तो करिकरोपमो विक्षिप्तो सैने शुभ्रे पंचशीर्षा विभोडगो ससक्षतजकल्पेन सुशीतेन सुगंधिना चंदनेन परार्घ्येन स्वनुलिप्तो स्वलंकृतो उत्तमस्त्री विमृदितो गंधोत्तम निषेवितो यक्षपन्नग गंधर्व देवदानवराविनो ददर्श स कपिस्तस्य बाहुशयन संस्थितो मंदरस्यांतरे सुप्तो महाहीरुषिताविव ताभ्यां सपरिपूर्णाभ्याम् उभाभ्यां राक्षसेश्वर सुशुभे चलसंकाश शृंगाभ्यामिव मंदर चूतपुन्नाग सुरभिर्बकुलोत्तम संयुत मृष्टान्नरस संयुक्तः पानगंधपुरःसर तस्य राक्षसराजस्य निश्चक्रां महामुखात् शयानस्य विनिश्वास पूरयन्निव तद्गृहम् मुक्तामणि विचित्रेण कांचनेन विराजिता मुकुटेनापवित्तेन कुण्डलोज्ज्वलिताननं रक्तचन्दनदिग्धेन तथा हारेण शोभिना पीनायत् विशालेन वक्षसा विराजिता पाण्डुरेणापविद्धेन क्षौमेन क्षतजेक्षणं महार्हेण सुसंवीतं पीतेनोत्तरवाससा मासराशिप्रतीकाशं निःश्वसन्तं भुजङ्गवत् गांगे महति तोयान्ते प्रसुप्तमिव कुञ्जरं चतुर्भिः काञ्चनैर्दीपैर्दीप्यमानं चतुर्दिशं प्रकाशीकृत सर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगताश्चापि ददर्श सुमहात्मनः पत्नी सप्रियभार्यस्य तस्य रक्षः पते गृहे शशिप्रकाशवदना वरकुण्डलभूषणाः अमलानमाल्याभरणा ददर्श हरियूथपः नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कगा वराभरणधारिण्यो निषन्नाददृशे कपि वज्रवैदुर्जगर्भाणि श्रवणान्तेषु योषितां ददर्श तापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरडाजमभिमानं तन्नभस्तारागणैरिव मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमा अंगहारैस्तथैवान्या कोमलैर्नृत्यशालिनी विन्यस्तशुभ सर्वांगी प्रसुप्ता वरवर्णिनी काचिद्वीणां परिस्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनी पोतमाश्रिता अन्या कक्षगतेनैव मड्डुकेनाशिते क्षणा प्रसुप्ता भामनी भाति बालपुत्रेव वत्सला पटहं चारु सर्वांगी न्यस्यसेते शुभस्तने चिरस्य रमणं लब्ध्वा परिस्वज्येव कामनी काचिद्वीणां परिस्वज्य सुप्ता कमललोचना वरं प्रियतमं गुह्यं सकामेव हि कामनी विपञ्चिं परिगृह्यान्या नियता नृत्यशालिनी निद्रावस्मनुप्राप्ता सह कान्तेव भामनी
अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः मृदङ्गं परिविध्याङ्गैः प्रसुप्ता मत्तलोचना भुजपाशान्तरस्थेन कक्षगेन कृशोदरी पनवेन सहा निन्द्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणं वत्समुपगुह्येव भामनी काचिदाडम्बरं नारी भुजसंभोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीमपविध्यान्या प्रसुप्ता भाति भामनी वसन्ते पुष्पसबला मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगुह्यावला सुप्ता निद्रावलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्गे शुश्रोणीं प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिस्वज्य वरस्त्रियः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव तासामेकान्तविन्यस्ते शयानां सैनेषु वेददर्शरूपसम्पन्ना मततां स कपिस्त्रियं मुक्तामणिशमायुक्तैर्भूषणैः सुविभूषितां विभूषयन्तीमिव च स्वश्रिया भवनोत्तमं गौरीं कनकवर्णाभामिष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरीं तत्र शयानं चारुरूपिणीं स तां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजा तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहरियूथपः आस्फोटयामास चुचुम्बपुच्छं ननन्दचिक्रीड जगौ जगाम स्तम्भा नरोहान् निपपात भूमो निदर्शयन् स्वां प्रकृतिं कपीनाम् इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुन्दरकाण्डे 10 ओम श्री सीतारामचन्द्रार्पणमस्तु। अथ एकादशः सर्गः अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगां चापरां चिन्तां सीतां प्रति महाकपि न रामेण वियुक्ता सा स्वप्तुमर्हति भामनी न भोक्तुं नाप्यलङ्कर्तुं नापानमुपसेवितुं नान्यं नरमुपस्थातुं सुराणामपि चेश्वरं नहि रामसमः कश्चित् विद्यते त्रिदशेष्वपि अन्येयमिति निश्चित्य भूयस्तत्र चचार स पानभूमौ हरिश्रेष्ठः सीता सन्दर्शनोत्सुकः क्रीडितेनापरः क्लान्ता गीतेन च तथा परा नृत्येन च परः क्लान्ता पानविप्रहतास्तथा मूर्जेषु मृदङ्गेषु चेलिकासु च संस्थिता तथा स्तरणमुख्येषु संविष्टा चापराः स्त्रियः अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसंलापशीलेन युक्तगीतार्थभाषिना देशकालाभियुक्तेन युक्तवाक्याभिधायिना रताधिकेन संयुक्तां ददर्श हरियूथपः अन्यत्रापि वरस्त्रीणां रूपसंलापसायिनां सहस्रं युवतीनां तु प्रसुप्तं स ददर्श देशकालाभियुक्तं तु युक्तवाक्याभिधायि तत् रताविरत संसुप्तं ददर्श हरियूथपः तासां मध्ये महाबाहु सुशुभे राक्षसेश्वरः गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः स राक्षसेन्द्रः सुशुभे ताभिः परिवृतः स्वयं करेणुभिर्यथारण्ये परिकीर्णो महाद्वीपः सर्वकामरूपेतां च पानभूमिं महात्मनः ददर्श कपिशार्दूलस्तस्य रक्षः पतिर्गृहे मृगाणां महिषाणां च वराहानां च भागशः तत्रन्यस्तानि मांसानि पालभूमौ ददर्श स रौक्मेषु च विशालेषु भाजनेष्वप्यभक्षितान् ददर्श कपिशार्दूलो मयूरान् कुक्कुटांस्तथा वराहवाध्रेनशकान् दधि सौवर्चलायुतान् शल्यान् मृगमयूरांश्च हनुमानन्ववीक्षत कृकलान् विविधांश्छागान् छस्कानर्धभक्षितान् महिषानेकशल्यांश्च मेषांश्च कृतनिष्ठितान् लेह्यानुच्चावचान् पेयान् भोज्यान्युच्चावचानि च तथाम्ललवणोत्तंसैर्विविधैरागखाण्डवैः महानुपुरकेयूरैरपविद्धैर्महाधनैः पानभाजनविक्षिप्तैः फलैश्च विविधैरपि कृतपुष्पोपहारा भूरधिकां पुष्यति श्रियं तत्र तत्र च विन्यस्तैः सुश्लिष्टशयनासनैः पानभूमिर्विना वहनिं प्रदीप्तेवोपलक्ष्यते बहुप्रकारैर्विविधैर्वरसंस्कारसंस्कृतैः मांसैः कुशलसंयुक्तैः पानभूमिगतैः पृथक् दिव्याः प्रसन्ना विविधाः सुराः कृतसुरा अपि शर्करासवमाध्विका पुष्पासवफलासवा वासचूर्णैश्च विविधैर्मृष्टास्तैस्तैः पृथक् पृथक् सन्तता सुशुभे भूमिर्माल्यैश्च बहुसंस्थितैः हिरण्मयैश्च कलशैर्भाजने स्फाटिकैरपि जाम्बूनदमयश्चान्ये कर्कैरभिसंवृता राजतेषु च कुम्भेषु जाम्बूनदमयेषु च पानश्रेष्ठं तथा भूमिं कपिस्तत्र ददर्श स सोपश्यच्छात्कुम्भानि शीधोर्मणिमयानि च तानि च पूर्णानि भाजनानि महाकपि क्वचिदर्धावशेषानि क्वचित् पीतान्यशेषतः क्वचिन्नैव प्रपीतानि पानानि स ददर्शः क्वचित् भक्ष्यांश्च विविधान् क्वचित् पानानि भागस क्वचिदर्धावशेषानि पश्यन् वै विचचारः शयनान्यत्र नारीणां शून्यानि बहुधा पुनः परस्परं समाश्लिष्य काचित् सुप्तावराङ्गना काचिच्च वस्त्र मन्यस्या अपहृत्योपगुह्य च उपगम्यावला सुप्ता निद्रावल पराजिता तासामुच्छ्वासवातेन वस्त्रं माल्यं च गात्रजं
नात्यर्थम स्पंदते चित्रं प्राप्य मंदमिवानिलं चंदनस्य च शीतस्य शीधोर्मधुरसस्य च विविधस्य च माल्यस्य पुष्पस्य विविधस्य च बहुधा मारुतस्तस्य गन्धं विविधमुद्वहन् स्नानानां चन्दनानां च धूपानां चैव मूर्छिता प्रभवो सुरभिर्गन्धो विमाने पुष्पके तदा श्यामावदातास्तत्रान्याः काश्चित् कृष्णावराङ्गना काश्चित् काञ्चनवर्णाङ्ग्यः प्रमदा राक्षसालये तासां निद्रावसत्वाच्च मदनेन विमूर्छितं पद्मिनीनां प्रसुप्तानां रूपमासीत् यथैव हि एवं सर्वमशेषेण रावणान्तःपुरं कपिः ददर्श स महातेजा न ददर्श च जानकीं निरीक्ष्यमाणश्च ततस्ताः स्त्रियः स महाकपिः जगाम महतीं शङ्कां धर्मसाध्वसङ्कितः परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थं धर्मलोपं करिष्यति न हि मे परदाराणां दृष्टिर्विषयवर्तिनी अयं चात्र मया दृष्टा परदार परिग्रह तस्य प्रादुरभूतचिन्ता पुनरन्या मनस्विना निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कामं दृष्टा मया सर्वा विश्वस्ता रावणस्त्रियः न तु मे मनसा किञ्चित् वैकृत्यमुपपद्यते मनो हि हेतुः सर्वेषाम् इन्द्रियाणां प्रवर्तने शुभाशुभस्वस्थासु तच्च मे सुव्यवस्थितं नान्यत्र हि मया शक्या वैदेही परिमार्गितुं स्त्रियो हि स्त्रीषु दृश्यन्ते सदा सम्परिमार्गणे यस्य सत्त्वस्य या योनिस्तस्यां तत्परिमार्गते न शक्यं प्रमदा नष्टा मृगीषु परिमार्गितुं तदिदं मार्गितं तावच्छुद्धेन मनसा मया रावणन्तः पुरं सर्वं दृश्यते न च जानकी देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् नैवापश्यत जानकीं तामपश्यन् कपिस्तत्र पश्यन्सान्यावरस्त्रियः अपक्रम्य तदा वीरः प्रस्थातुमुपचक्रमे स भूयः सर्वतः श्रीमान् मारुतिर्यत्नमाश्रितः आपान भूमिमुत्सृज्य तां विचेतुं प्रचक्रमे। जय जय। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुंदरकांडे एकादशं श्री सीतारामचंद्रार्पणमस्तु। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद पुरुषोत्तमा।